मो वीरद्रजकसोज पुष्य विश्वमानुषक साह्या मदा समार्यन्तया आयुजा सहस्कृतेन सहसा सहस्वता मन्युरिन्द्रो मन्युरेवासदेवो मन्युरहोता वरुणो जातवेदाः मन्युं विषाईळते मानुषीर्या पाहिनो मन्यो तपसा सजोषाः अभी मन्यो तपसस्तवीयान्तपसा विजहिशत्रून् अमित्रः वृत्रः दस्युहाद विश्वावसोऽन्याभरा त्वन्नः त्वमन्यो अभिभूत्योजा स्वयम्भूर्भामो अभिमादिशाः विश्वचर्षणिः सहोरिः सहा वानस्मास्वोजपृतानासु देहि अभागः सन्नपरे एतो अस्मितवक्रत्वादविदस्य प्रचेतः तन्त्वा मन्योऽक्रतुर्जहीलाम् स्वातनोर्बालतेजायमेहि अयम् ते अस्मिपमेक्यर्वाङ् प्रतीचेनः साहुरे विश्वधायः मन्यो वज्रन्नभिमावृत्स्वनावदस्योऽनृतपोऽध्यापे अभिप्रेहि दक्षिणतो भावा मेधा वृत्राणि जङ्घना बहूरि जुहोमि ते धरुणम् मध्वो अग्रामुभा उपां शुप्रातमापि भावा त्वया मन्ये सरथमाजन्तो हर्षमाणासो दृशिता मारुत्वः तिग्मेश वायुधा संशिषानाभिप्रयम् तुररो अग्निरूपाः अग्निरेव मन्योत्विषितः साहस्वसेनानीर्नः सहुरे हूतयेधि हत्वा यशत्रोन्विभाजस्ववेद ओजो विमानो विमृधो नृदस्व सहस्वमन्यो अभिमातिमस्मे रुजन्मृणन् प्रामृणन् प्रेहि शत्रून् उग्रन्ते पाजो नन्वारु रुद्रे वशे विसन्नैसेकजत्वम् एको बहूनाम समन्यवेलतो विषम् विषंयुधा ये संशेषाधि अमृतर्त्वयायुजा वयम् युवन्तम् घोषम् विजयाय कृण्महे विजय शकृदिन्द्रायवानवब्रवोऽस्माकम् मन्योऽधिपा भवेह प्रियम् ते नाम सहुरे गृणीमसि विद्वादमुत्संयता आबभूथा आभूत्या सहजा वज्रसायकसो बिभर्ष्य विभूत उत्तारम् कृत्वा आनो मन्यो समेद्येदिमाधनस्य पुरोहूत संसृजे संसृष्टम् धनाम्भयम् समाकृतमस्मभ्यम् दत्ताम् वरुणश्च मन्यो भियम् दधानाहृदायेषु शत्रापः पराजितासो अपलायन्ताम्।